रं रक्तवर्णं दिनकरवदनं तीक्ष्णं श्राकराळं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिभद्रं रं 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 राजयोगम् सकल शुभनिधिं सप्तवेदालवेद्यं रं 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 राक्षसान्तम् सकल दिशयशं रामदूतं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेद वेदान्तदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपं खं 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 कालचक्रं सकल दिशयशं रामदूतं नमामि इंद्रवन्द्यं जलनिधिकलनं सौम्य साम्राज्यलाभम् इं सिद्धियोगम् गतजनसदयम् आर्यपूजाचिताङ्गम् इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं चित्स्वरूपम् सकल दिशयशं रामदूतं नमामि सं सं साक्षिभूतम् विकसितवदनं पिङ्गलाक्षं सुरक्षं सं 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 सत्यगीतम् सकलमुनिरुतं शास्त्रसम्पत्करीयं सं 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 सामवेदम् निपुणसुललितं नित्यतत्त्वस्वरूपं सं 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 सावधानम् सकल दिशयशं रामदूतं नमामि हं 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 हंसरूपम् स्फुटविकटमुखं सूक्ष्म सूक्ष्मावतारं हं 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 अन्तरात्मम् रविशसि नयनं रम्यगम्भीरवीमं हं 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 अट्टहासम् सुरवरनिलयम् ऊर्ध्वरोमं कराळं हं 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 हंसहंसम् सकल दिशयशं रामदूतं नमामि